सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। 27तमः श्लोकः। जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम्। पदच्छेदः। जपः जल्पः शिल्पं सकलम् अपि मुद्राविरचना गतिः प्रादक्षिण्यक्रमणम् अशनादि आहुतिविधिः प्रणामः संवेशः सुखम् अखिलम् आत्मार्पणदृशा सपर्यापर्यायः तव भवतु यत् मे विलसितम्। अन्वयः। हे भगवति, जल्पः जपः सकलमपि शिल्पं मुद्राविरचना गतिः प्रादक्षिण्यक्रमणम् अशनादि आहुतिविधिः संवेशः प्रणामः अखिलं सुखं मे यत् विलसितम् आत्मार्पणदृशा तव सपर्यापर्यायः भवतु। सर्वमपि स्वचेष्टितं भवानीपरत्वेन भवतु इति कविः प्रार्थयति। हे भगवति, जल्पः जपः भवतु। जल्पः यादृच्छिकसल्लापः, वाग्व्यवहारः, वाग्व्यापारः, भाषणं, कथनम्, उक्तिः जल्पः। जपः भवतु। मन्त्रजपः जप्यते इति जपः। मम जल्पः जपत्वेन भवतु। मम शब्दरूपं सकलं जपत्वेन पर्यवस्यतु। जल्पादीनां जपादिरूपता विधेया। सकलमपि शिल्पं मुद्राविरचना भवतु। शिल्पं करकौशलं हस्तव्यापाररूपं कलाकौशलादिकर्म हस्तविन्यासादि क्रियानिचयः क्रियासमूहः। सरलरीत्या हस्ताभ्यां यद्यद् विरच्यते यद्यद् क्रियते पाकः वा परिवेषणं वा लेखनं वा चित्ररचनं वा स्थलशोधनादिकं वा तत्सकलमपि समस्तमपि सर्वमपि मुद्राविरचना भवतु। मुद्राविधानत्वेन पर्यवस्यतु। मुद्राणां विरचना मुद्राकरणं हस्तव्यापाररूपं सर्वमुद्रात्वेन तव सन्तोषकरं भवतु। मुदं रातीति मुद्रा देवी प्रीत्यर्थं दशमुद्राः आगमशास्त्रे प्रसिद्धाः सन्ति। संक्षोभ द्रावण आकर्ष वश्य उन्माद महांकुश खेचरी बीज योनि त्रिखण्डात्मकानां मुद्राणां विरचना भवतु मम शिल्पम्। दशमुद्रा समाराध्या इति ललिता सहस्रनाम स्तोत्रे देव्याः नाम स्मरामः। यः कोऽपि मम करव्यापारः देवी प्रीत्यर्थं मुद्राकरणत्वेन पर्यवस्यतु इति। गतिः प्रादक्षिण्यक्रमणं भवतु। गतिः यादृच्छिकगमनं पादेन्द्रियव्यापारः पादप्रक्षेपः पादचलनं प्रादक्षिण्यक्रमणं प्रदक्षिणक्रिया प्रदक्षिणमित्युक्ते दक्षिणावर्तेन देवादिकम् उद्दिश्य भ्रमणम्। मन्दिरेषु वयं प्रदक्षिणं कुर्मः खलु। प्रदक्षिणस्य भावः प्रादक्षिण्यं तस्य क्रमणं प्रदक्षिणविधानं। गीतायां नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वत्र भगवच्चैतन्यमस्ति इति विचिन्त्य अस्ति प्रदक्षिणक्रमः। अशनादि आहुतिविधिः भवतु। अशनादि अशनं भक्षणं ल्युडन्तं रूपम्
अशनम् आदि यस्य अशनादि भक्षणादि कर्म ओदनादि यत्किञ्चित् पदार्थ चर्वणम् आदि इत्यनेन भक्ष्य चोष्य पेय लेह्य खाद्य चर्व्य शब्दाः अनेन गृह्यन्ते। आहुति विधिः आहुतीनां देवतोद्देशेन हविः प्रक्षेपणात्मकानां विधिः करणं देवोद्देशेन मन्त्रोच्चारणपूर्वकम् अग्नौ हविर्निक्षेपः आहुतिः। आहुतीनां प्रक्षेपरूपा क्रिया यागः हवनम्। द्रव्यप्रक्षेपणानां विधिः अनुष्ठानम् आहुतिविधिः। जठराग्नौ समर्प्यमाणं चतुर्विधं भोजनमपि देव्याः होमाकृतित्वेन भवतु होमकर्म भवतु होमविधानं भवतु इति। गीतायां श्लोकोऽस्ति अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् इति। भगवान् जठराग्निरूपेण उदरे वर्तते। यदा भोजनं मुखे स्थापयामः तदा होमकुण्डे निक्षिपामि समर्पयामि इति भावः भवतु। संवेशः प्रणामः भवतु। संवेशः शयनं निद्रा प्रणामः भवतु। नमस्कारः प्रणतिः साष्टाङ्गनमस्कारः। प्रणामस्यापि दण्डवत् प्रणिपातरूपत्वात् मम संवेशः तथात्वेन भवतु इति। मम संवेशः पतनरूपः अभिवादनविशेषः भवतु। शयनसमये देव्याः पादकमलयोः साष्टाङ्गनमस्कारं करोमीति भावः भवतु इति। एवं प्रकारेण अखिलं सकलं सुखं सुखकरं वस्तु शब्दस्पर्शरूपरसगन्धादिकं विषयसुखमखिलं सुखत्वेन मन्यमानं यत्किमपि सुखसाधनव्यापारः शब्दादिविषयेभ्यः यत् यत् सुखं प्राप्यते तत्सर्वं मे मम अखिलं सुखं मे यत् प्रसिद्धं विलसितं विलासः यथेच्छा विहारः विविधं चेष्टितम् उच्यते क्रियते गम्यते भुज्यते सुप्यते चेति पञ्चविधाः शारीरिकक्रियाः सर्वाः अपि तत् आत्मार्पणदृशा आत्मार्पणबुद्ध्या धिया आत्मनिवेदनम्। यथा अर्घ्यपुष्पादिसमर्पणं तथा आत्मसमर्पणम् आत्मानं समर्पयामि इति बुद्ध्या सर्वं देव्याः कृते इति अर्पणधिया यथा नारायणायेति समर्पयामि तथा सुखं सर्वं यत् विलसितं तत् आत्मार्पणदृशा तव ते देव्याः सपर्यापर्यायः सपर्या पूजा तस्याः पर्यायः रूपान्तरं नामान्तरं पूजाक्रमः नमस्या भवतु भूयात् जायताम् सपर्यावत् तव सन्तोषकृत् भवतु पूजारूपत्वेन परिणमतु पूजायाः अपरनामधेयः भवतु पूजात्मकः भवतु तद्विषयः भवतु यो यो विलासः मया क्रियते सः सर्वोऽपि ब्रह्मार्पणरूपेण पर्यवस्यतु मम सकलसुखानुभवाः सकलचेष्टाः च तव पूजारूपत्वेन भवन्तु इति। गन्धपुष्प धूप दीप नैवेद्यादि पञ्च उपचारादीनाम् अपेक्षया स्वेच्छया सर्वत्र सर्वदा सुलभैः पदार्थैः यदि महापूजनं भवति तर्हि देव्याः परितोषः भवति। अस्माकं मनोभावः शरीरं चैव सामग्र्यः भवन्ति इतरसामग्रीणाम् अपेक्षापि नास्ति। उक्तं गीतासु यत् करोषि यदश्नासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम्। समर्पणश्लोकाः नैके प्रसिद्धाः सन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेर्स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।
एवं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् इति पुनः आत्मा त्वं गिरिजामतिः सहचराः प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिण विधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् इति शिवमानसपूजास्तोत्रेऽपि जल्पः यथेष्टं भाषणं जपः मन्त्रादि जपरूपः भवतु शिल्पं कायिकव्यापारः मुद्राविरचना पूजाङ्गमुद्राकरणं भवतु गतिः यथेष्टगमनं प्रादक्षिण्यक्रमणं भवतु अनादि भोजनपानादिकम् आहुतिविधिः होमविधानं भवतु संवेशः शयनं प्रणामः दण्डवत् पतनं भवतु निद्रादि अखिलं समस्तं सुखम् आत्मसमर्पणबुद्ध्या तव पूजाक्रमः भवतु इति सर्वसमर्पणभावः अस्य श्लोकस्य। पुनः श्लोकं पठामः। जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।